तस्मै देवाय हविषा विधेम। जो सब प्रकाश स्वरूप और जिसने प्रकाश करने हारे सूर्य चंद्रमा आदि पदार्थ उत्पन्न करके धारण किए हैं, जो उत्पन्न हुए संपूर्ण जगत का प्रसिद्ध स्वामी एक ही चेतन स्वरूप था, जो सब जगत के उत्पन्न होने से पूर्व वर्तमान था, वह इस भूमि और सूर्य आदि को धारण कर रहा है। हम लोगों सुख स्वरूप शुद्ध परमात्मा के लिए ग्रहण करने योग्य योगाभ्यास और अति प्रेम से विशेष भक्ति किया करें। ओम यात्मदा बलदा यस्य विश्व उपासते प्रशिषं यस्य देवाः यस्य छाया अमृतम यस्य मृत्युः कस्मै देवाय हविषा विधेम। जो आत्मज्ञान का दाता शरीर आत्मा और समाज के बल का देने हारा, जिसकी सब विद्वान लोग उपासना करते हैं और जिसका प्रत्यक्ष सत्य स्वरूप शासन न्याय अर्थात शिक्षा को मानते हैं, जिसका आश्रय ही मुख्य सुखदायक है, जिसका न मानना अर्थात भक्ति न करना ही मृत्यु आदि दुख का हेतु है। हम लोगों सुख स्वरूप सकल ज्ञान के देने हारे परमात्मा की प्राप्ति के लिए आत्मा और अंतःकरण से भक्ति अर्थात उसी की आज्ञा पालन करने में तत्पर है। ओम यः प्राणतो निमिषतो महित्वैक इन्द्राजा जगतो बभूव यैषे यस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। जो प्राण वाले और अप्राणी रूप जगत का अपनी अनंत महिमा से एक ही विराजमान राजा है, जो इस मनुष्य आदि और गौ आदि प्राणियों के शरीर की रचना करता है, हम लोग सुख स्वरूप सकल ऐश्वर्य के देने हारे परमात्मा की उपासना अर्थात अपनी सकल उत्तम सामग्री को उसकी आज्ञा पालन में समर्पित करके विशेष भक्ति करें। ओम येन द्योरुगा पृथिवी च धीरा येन स्वहस्ताभितां येन नाकः योऽन्तरिक्षे रजसो विमानं कस्मै देवाय हविषा विधेम। जिस परमात्मा ने तीक्ष्ण स्वभाव वाले सूर्य आदि और भूमि को धारण, जिस जगदीश्वर ने सुख को धारण और जिस ईश्वर ने दुख रहित मोक्ष को धारण किया है, जो आकाश में सब लोक लोकांतरों को विशेष मानयुक्त अर्थात जैसे आकाश में पक्षी होते हैं वैसे सब लोगों का निर्माण करता और भ्रमण कराता है, हम लोग सुखदायक कामना करने योग्य पर ब्रह्म की प्राप्ति के लिए सब सामर्थ्य से विशेष भक्ति करें। ओम प्रजापतेन त्वरिताननु विश्वाजातानि परितावभूव यत्कामास्ते जुमस्तन्नो अस्तु वयं श्याम पतयोरयीनाम। हे सब प्रजा के स्वामी परमात्मा, आपसे भिन्न दूसरा कोई उन्हें सब उत्पन्न हुए जड़ चेतन आदि को नहीं तिरस्कार करता, अर्थात आप सर्वोपरि हैं। जिस जिस पदार्थ की कामना वाले हम लोग आपका आश्रय लें और वांछा करें, उसकी कामना हमारी सिद्ध होवे, जिससे हम लोग धनेश्वरियों के स्वामी हो। ओम सानो बंधुर्जनिता सविधाता धामानि वेद भुवनानि विश्वा यत् देवा अमृतमानुषाणां धामन्नधैरयन्त। हे मनुष्यों, वह परमात्मा अपने लोगों को भ्राता के समान सुखदायक, सकल जगत का उत्पादक, वह सब कामों का पूर्ण करने हारा संपूर्ण लोक मात्र और नाम स्थान जन्मों को जानता है और जिस सांसारिक सुख दुख से रहित नित्य आनंद युक्त मोक्ष स्वरूप धारण करने हारे परमात्मा में मोक्ष को प्राप्त होके विद्वान लोग स्वेच्छा पूर्वक विचरते हैं, वही परमात्मा अपना गुरु, आचार्य, राजा और न्यायाधीश है। अपने लोग मिलके सदा उसकी भक्ति किया करें। ओम अग्नेनाय सुपथा राये अस्मान् विश्वानि देव वयुनानि विद्वान् यो योधस्मजूरान् मेनो भूयिष्ठां ते नमोक्तिं विधेम। हे स्वप्रकाश ज्ञान स्वरूप, सब जगत के प्रकाश करने हारे सकल सुखदाता परमेश्वर, आप जिससे संपूर्ण विद्या युक्त हैं, कृपा करके हम लोगों को विज्ञान व राज्येश्वर की प्राप्ति के लिए अच्छे धर्मयुक्त आप लोगों के मार्ग से संपूर्ण प्रज्ञान और उत्तम कर्म प्राप्त कराइए और हमसे कुटिलता युक्त पाप रूप कर्म को दूर कीजिए। इस कारण हम लोग आपकी बहुत प्रकार की स्तुति रूप नम्रता पूर्वक प्रशंसा सदा किया करें और सर्वदा आनंद में रहें। शांति कर्णम, पेज संख्या 16, मन संख्या 15। ओम सन्नो वातः पवतां सन्नस्तपतु सूर्यः सन्नः कनिक्रददेवः प्रजन्यो अभिवर्षतु। ॐ आहानिशं भवन्तु नः सम्रात्रि प्रतिधीयतां सन्न इन्द्राग्नि भवतां मयोभि सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रापूषणा वाजसातौ समिद्रा सोमा सुविताय संयो। ॐ सन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिसवन्तु नः। ॐ द्यौ शान्ति अन्तरिक्षं शान्तिः पृथिवी शान्ति आपः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शांति ब्रह्म शांतिः सर्वं शांतिः शांतिरेव शांतिः सामा शान्तिरेधि। ॐ तत्क्षुदेव हितं पुरस्ताक्षुक्रमुचरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्ररवाम शरदः शतं अदीनाशाम शरदः शतं भूयश्च शरदः शता। ॐ यजाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ येन कर्माणि पशो मनीषिणो यजे कृण्वन्तु विदथे सुधीराः यद पूर्वं यच्छमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। ॐ यत् चेतो धृतिश्च यज्योतिरन्तर अमृतं प्रजासु यस्मान् किंचन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यजस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। ॐ यस्मिन् सामयजुंसि यस्मिन् प्रतिष्ठितारथनाभाविवाराः यस्मिन् चितं सर्वमूतं प्रजानां तन्मे मनः शिव संकल्पमस्तु। ॐ सुसारथिरस्वानिव यन्मनुष्याने नीयते अभिसुर्विभाजिन इव ऋतपृष्ठं यदजिरं जविष्ठं तन्मे मनः शिव संकल्पमस्तु। ॐ सना पवस्व संगवे संजनाय समावते संराजनोषधीभ्यः। ॐ अभयं नः प्रत्यन्तरिक्षमभयं द्यावा पृथिवी उभे इमे अभयं पश्चादभयं पुरस्तादुत्तरादरात् अभयं नो अस्तु। ॐ अभयं मित्रादभयं अमित्रादभयं ज्ञातादभयं परोक्षात् अभयं नक्तमभयं दिवाना सर्वा आशा मम मित्रं भवन्तु इति शांतिकरणम्। अब आचमन करेंगे। राइट हैंड में सभी जल ले लीजिए। स्वाहा के बाद में पीना है। ओम अमृतोपस्तन्मसि स्वाहा। दूसरी बार ओम अमृताभिधानमसि स्वाहा। तीसरी बार ओम सत्यम यशा श्रीमयी श्री शंताम स्वाहा। अब हाथ को धो लेना है। अब लेफ्ट हैंड में कर लें। राइट हैंड के दो फिंगर्स निकालनी है, पहले दायां फिर बायां। ओम वाङ्मयस्यस्तु। ओम नसो मे प्राणोऽस्तु। ओम अक्ष्णोर्मे चक्षुरस्तु। ओम कर्णयोर्मे श्रोत्रमस्तु। ओम बाहुर्मे बलमस्तु। ओम ऊर्ध्वोर्मे ओजोऽस्तु। ओम अरिष्टानि लिंगानि तनोस्त्वा मे सह सन्तु। अब दीपक जलाएंगे। दीपक प्रज्वलित करेंगे। ओम अब कपूर से अग्नि प्रज्वलित करें। ओम भूर्भुवः स्वः। ओम भूर्भुवः स्वद्योरिव भूम्ना पृथिवीव वरिम्ना तस्यास्ते पृथिवी देवयजनी पृष्ठे अग्नि मन्नाद मन्नाद्यायादधि। हवन कुंड में स्थापित करें। दीपक सभी स्थान कुंड में रख दीजिए आप। थोड़ी सी घी डाल दीजिए। ओम स्वाग्ने प्रतिजागहि त्वमिषा पूते संस्थिते भामयं च अस्मिन् सदस्ते अत्युतरस्मिन् विश्वे देवाय यजमान च सीदत। अब तीन समिधाएं लेंगे घी में डुबो करके और बारी बारी से स्वाहा के बाद में डालना। पहले समझा लीजिए, स्वाहा के बाद में अग्नि में स्थापन करना। ओम अयंतयत्मयात्मा जात वेदस्ते मेधस्ववर्धस्वचेधवर्धया चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसि। नानादेन समेधय स्वाहा। इदमग्ने जातवेदसे नमः। दूसरी समिधा। ओम समिधा अग्निं तुवसितधृतैरबोधयतातिथिम् आस्मिन् हव्याजुहोदन। ॐ सुसमिधाय शोचिषे घृतं तीव्रं जुहोतन अग्नये जातवेदसे स्वाहा। इदमग्नये जातवेदसे नमः। तीसरी समिधा। ॐ तन्त्वा अब घी की आहुति डालनी है 5 बार। ओम अयंतयत्मयात्मा जातवेदस्ते मेधस्ववर्धस्वच्छेदवर्धया चास्मान् प्रजया प्रसुद्धब्रह्मवर्चसे नानादेन समेधय स्वाहा। इदमग्ने जातवेदसे नमः। ओम अयंतयत्मयात्मा जातवेदस्ते मेधस्ववर्धस्वच्छेदवर्धया चास्मान् प्रजया प्रसुद्धब्रह्मवर्चसे नानादेन समेधय स्वाहा। इदमग्ने जातवेदसे नमः। ओम अयंतयत्मयात्मा जातवेदस्ते मेधस्ववर्धस्वच्छेदवर्धया चास्मान् प्रजया प्रसुद्धब्रह्मवर्चसे नानादेन समेधय स्वाहा। इदमग्ने जातवेदसे नमः। ओम अयंतयत्मयात्मा जातवेदस्ते मेधस्ववर्धस्वच्छेदवर्धया चास्मान् प्रजया प्रसुद्धब्रह्मवर्चसे नानादेन समेधय स्वाहा। इदमग्ने जातवेदसे नमः। ओम अयंतयत्मयात्मा जातवेदस्ते मेधस्ववर्धस्वच्छेदवर्धया चास्मान् प्रजया प्रसुद्धब्रह्मवर्चसे नानादेन समेधय स्वाहा। इदमग्ने जातवेदसे नमः। जल सेचन। पूर्व दिशा में जल का छिड़काव करना। ओम आदित्यनुमन्या स्वाहा। पश्चिम दिशा में ओम अनुमते अनुमन्या स्वाहा। उत्तर दिशा में ओम सरस्वती अनुमन्या स्वाहा। अब चारों दिशा। ओम देव सवितः प्रसुवयज्यं प्रसुवयज्यपतिं भगाय दिव्यो गन्धर्वः केतपुकेतं नः पुनातु वाचस्पतिर्वाचं नः स्वरतु। पूर्व दिशा से चारों दिशा। घी की आहुति डालनी है। दक्षिण दिशा, उत्तर दिशा, तो बीच में। ओम अग्नये स्वाहा। इदमग्नये धन्वमः। ओम सोमाय स्वाहा। इदं सोमाय नमः। ओम प्रजापते स्वाहा। इदं प्रजापते नमः। ओम इंद्राय स्वाहा। इदम इंद्राय नमः। अब सामग्री की आहुति डालनी है। पूरा चल रहा। ओम सूर्यो ज्योति ज्योति सूर्या स्वाहा। ॐ सूर्यो वचो ज्योतिर्वचा स्वाहा। ॐ ज्योति सूर्य सूर्यो ज्योति स्वाहा। ॐ सजुर्देवेन सविता सजुरुषस्थेन्द्रवत्याजुषाना सूर्यो वेतु स्वाहा। ॐ अग्निर्ज्योति ज्योतिरग्नि स्वाहा। ॐ अग्निर्वचो ज्योतिर्वचा स्वाहा। ॐ स्वाहा। ॐ सजुर्देवेन सविता सजुरातेन्द्रवत्याजुषानो अग्निर्वेतु स्वाहा। ॐ पूरग्नये प्राणय स्वाहा। इदमग्नये प्राणय इदं नमः। ॐ वर्वाय व्यापनाय स्वाहा। इदं वाय व्यापनाय इदं नमः। ॐ स्वरादित्याय व्यनय स्वाहा। इदमादित्याय व्यनय इदं नमः। ॐ भूर्भुवः स्वरग्निवायवादित्येभ्यः प्राणापानव्यानेभ्यः स्वाहा। इदमग्निवायवादित्येभ्यः प्राणापानव्यानेभ्यः इदं नमः। ॐ आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवः स्वर्वो स्वाहा। ॐ यां मेधां देवगणा पितरश्चोपासते तया मामद्य मेधयाग्ने मेधाविनं कुरु स्वाहा। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रान्तन्नयासुव स्वाहा। ॐ अग्नेन येषुपथा राये अस्मान् विश्वानि देव वयुनानि विद्वान् यो योधस्मजुहुरानि मेनो भूयिष्ठां ते नमः विधेम स्वाहा। अब केवल घी की आहुति। ॐ भूरग्नये स्वाहा। इदमग्नये इदं नमः। ॐ भूर्वायवे स्वाहा। इदं वायवे इदं नमः। ॐ स्वरादित्याय स्वाहा। इदमादित्याय इदं नमः। ॐ भूर्भुवः स्वरग्निवायवादित्येभ्यः स्वाहा। इदमग्निवायवादित्येभ्यः इदं नमः। सुस्फुटम्। ॐ यदस्य कर्मणो यद्गिरीरिचं यद्वान्यूनमिहाकरम् अग्निष्टसृष्टकृतविद्या सर्वं सृष्टं सुहृतं करोतु मे। अग्नये सृष्टकृते सुहृतहुते सर्वप्रायश्चिताहुतीनां कामानां समर्थयते सर्वाणां कामान् समर्थय स्वाहा। इदमग्नये सृष्टिकृते इदं नमः। ॐ स्वाहा। इदं प्रजापते इदं नमः। केवल घी की आहुति। ॐ भूर्भुवः स्वः अग्नयायुंसि पवसया सुवोर्जमिषं च न आरेवाधस्वरुरुचनां स्वाहा। इदमग्नये भौमानये इदं नमः। ॐ भूर्भुवः स्वः अग्निऋषिः पवमानः पाञ्चजन्या पुरोहितः तमीमहे महागयं स्वाहा। इदमग्नये भौमानये इदं नमः। ॐ भूर्भुवः स्वः अग्ने पवस्व स्वपायस्मे वर्चः सुवीर्यं दधद्रयिमयि पोषं स्वाहा। इदमग्नये भौमानये इदं नमः। ॐ भूर्भुवः स्वः प्रजापतेन त्वरितानन्यो विश्वाजातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयो रयीणां स्वाहा। इदं प्रजापते इदं नमः। अब सामग्री भी डालेंगे। ॐ तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेरु। अवयासि यजिष्ठो वहिन्तमा सोऽसुजानो विश्वाद्विशांसि प्रमुधस्मा स्वाहा। इदमग्निवरुणाभ्यामिदं नमः। ॐ सत्वं नो अग्नेवमो भवति नेदिष्ठो वस्याउषसौ व्यसौ अवयच्छनु वरुणं रणानो विहिमिडीकं सुहवो नयेधि स्वाहा। इदमग्निवरुणाभ्यामिदं नमः। ॐ इमं मे वरुणसुधि हवमद्या च मिडय वामयच्चुराचकी स्वाहा। इदं वरुणाय नमः। ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्थिराशास्ति यजमानो हविर्भि अहिरमानो वरुणेह वोध्यरिशं समान आयु प्रमोषि स्वाहा। इदं वरुणाय नमः। ॐ एते शतं वरुणैः सहस्रं यजियापासा वितता महन्तः देभिर्नो अतिशविदोत विष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गा स्वाहा। इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुदेभ्यः स्वर्गेभ्यो इदं नमः। ॐ मायाश्च यज्ञे यस्य न विशसि पाश सत्यमित्वमायायसि आयानो यज्ञं वास्यया नो देहि भेषजं स्वाहा। इदमग्नये ऐसे इदं नमः। ॐ दुतमं वरुण पाशमस्मदवादधं वि मध्यमं सखाय अथा वयमादित्यगते तवानागसु अदितेश्यां स्वाहा। इदं वरुणाय आदित्याय अदितये च इदं नमः। ॐ भवतनः समनसौ सचेतसावरीपसौ मायज्यं हिंसिष्टं मायजपति जातवेदसौ शिवौ भवतमदेन स्वाहा। इदं जातवेदोभ्यामिदं नमः। अब महामृत्युंजय मंत्र से आहुति डालेंगे। लास्ट जिनके पास सामग्री की ना हो वे अपने अपने घरों में सामग्री की पात्रों में ले लीजिए और समिधाएं कम हो तो अग्नि में अग्नि कुंड में स्थापित कीजिए। समिधाएं अब हम दीर्घायु के लिए तच्चक्षुर देवहितम इस मंत्र से 3 आहुतियां करेंगे। ये मंत्र संध्या में भी महर्षि दयानंद सरस्वती जी ने विनियोग किया है और शांतिकरणम में भी इस मंत्र का हमने भी पाठ किया। सभी इस मंत्र का पाठ करेंगे। उससे पहले बोलेंगे वेद सब सत्य विद्याओं का पुस्तक है। वेद का पढ़ना, पढ़ाना, सुनना, सुनाना हम सब आर्यों का परम धर्म है। वेदा में परमं चक्षुः परमं चक्षुः वेदाहमे वेदाहमे परमं बलम परमं बलम वेदाहमे वेदाहमे परमं धाम परमं धाम वेदाहमे वेदाहमे ब्रह्म च उत्तमम्। ब्रह्म च उत्तमम्। ॐ तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतं अदीनाः स्याम शरदः शतं भूयश्च शरदः शतात्। इस मंत्र का अर्थ जान लीजिए। तत् वह परमेश्वर चक्षुः सबको देखने वाला, सबको निरंतर सतत जान रहा है, हमारे सब कर्मों का साक्षी है। देवहितम जो भी देव हैं, दाता हैं, जो विद्या, ज्ञान, धन, अन्न, अभय आदि का दान कर रहे हैं, वे सभी देव हैं, देवता हैं, देवी हैं। उनका परमात्मा हितम हित करने वाला है। पुरस्तात् जो परमेश्वर पूर्व सृष्टि में भी था, अभी भी वर्तमान है, विद्यमान है। और शुक्रम वह शीघ्रकारी परमेश्वर उच्चरत आगे भी भविष्य में भी विद्यमान रहता है। तीनों कालों में जो सबको देख रहा है, देवों का हित कर रहा है, विद्वानों का हितकारी है, वह परमेश्वर तीनों कालों में विद्यमान रहता है। पश्येम देखें, शरदः शतम 100 शरद ऋतुओं तक। शरद ऋतु वर्ष में एक ही बार आती है, इसलिए 100 शरद ऋतुओं का अर्थ है 100 वर्षों तक हम उस परमेश्वर को देखें और स्वस्थ रहें आँखों से, इंद्रियों से। जीवे म जीवें जीवित रहें, स्वस्थ हो रहते हुए जीवित रहें। शरदः शतम 100 शरद ऋतुओं तक, 100 वर्षों तक। शृणुयाम सुने, उस परमेश्वर को सुने, उस परमेश्वर को जानते हुए जिए, उस परमेश्वर की वाणी, वेदवाणी को श्रवण करते हुए, उसके संदेश प्राप्त करते हुए, उपदेश आदेश प्राप्त करते हुए विद्वानों से, शास्त्रों से, वेदों से हम 100 वर्षों तक, 100 शरद ऋतुओं तक जिए, सुने। प्रब्रवाम बोलें, शरदः शतम 100 वर्षों तक उस परमेश्वर का गुणगान करें, क्योंकि सबसे ज़्यादा वही पूजनीय है, वही सम्माननीय है, वही जानने योग्य है। और अदीनाह स्वतंत्र रहें, अधीन रहें, स्वाधीन रहें। शरदः शतम 100 शरद ऋतुओं तक, 100 वर्षों तक। भूयश्च शरदः शतात् 100 वर्षों से अधिक भी हम जीवें, जीवित रहें, स्वस्थ रहें, सुखी रहें, शांत रहें, प्रसन्न रहें, उन्नति करें, स्वस्थ रहें 100 वर्षों तक। तो आइए इस पवित्र मंत्र से, पावन मंत्र से 3 बार इन भावों को मन में रखते हुए अपने लिए, अपने परिवार, समाज के लिए, सबके लिए ये आहुतियाँ प्रदान करेंगे। सभी मंत्र पाठ करें, जिन जिनको मंत्र आते हैं। ओम तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतम् अदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् स्वाहा। ॐ तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् स्वाहा। ॐ तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् स्वाहा। अब हम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। इस मंत्र से 108 आहुतियां देंगे, एक माला की आहुतियां देंगे। इसका अर्थ भी जान लीजिए। ये मुक्तिदायक मंत्र है। समस्त दुखों, जन्म मृत्यु आदि दुखों से हमें मुक्त करने वाला, छुड़ाने वाला मंत्र, बड़ा प्रसिद्ध मंत्र है। इसका अर्थ जान लीजिए। सभी मंत्र का पाठ कीजिए एक बार। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृतात्। त्रयम तीन का, तीन चीजें कौन सी हैं? एक हम सब जीवात्माएं, हम सभी जीव प्राणी। एक द्वितीय चीज है जो ये जगत है, संपूर्ण सृष्टि, सूर्य, पृथ्वी, जल, अग्नि, वायु, आकाश, हमारे शरीर और जितना भी ब्रह्मांड है, संसार है, ये दूसरी चीज है। तीसरी वस्तु है इस जगत का कारण, परमाणु, प्रकृति, मटेरियल, रॉ मटेरियल, जिससे परमात्मा ने संपूर्ण सृष्टि की रचना की है। तो इन तीन वस्तुओं का स्वामी कारण जगत, कार्य जगत और हम सब जीवों प्राणियों का जो स्वामी है अंबकम, त्रयंबकम है, जो परमेश्वर है, इन तीनों का स्वामी यजामहे, हम उसका यजन करते हैं। उसने बतलाया वेदों में यज्ञ करो, तो हम उसकी आज्ञाओं का पालन करते हैं, यज्ञ करते हैं। जितने भी अच्छे कार्य हैं वो सभी यज्ञ कहलाते हैं। किसी को सहयोग करना यज्ञ है, दान देना यज्ञ है अच्छे कार्यों में, किसी की रक्षा करना यज्ञ है, किसी की सेवा करना यज्ञ है, किसी की चिकित्सा करना यज्ञ है, अपराधियों को दंड देना यज्ञ है। तो जितने भी अच्छे कार्य हैं वो सभी परोपकार के कार्य यज्ञ कहलाते हैं। हमारी वैदिक भारतीय संस्कृति को किसी एक शब्द से कहा जाए तो वह शब्द है यज्ञ। हमारी यज्ञीय संस्कृति है। सा प्रथमा संस्कृतिर्विश्ववारा, संस्कृति कहते हैं सम अच्छे कृति क्रियाएं, जिसमें जिन लोगों के द्वारा अच्छी क्रियाएं की जाती हैं वहां संस्कृति वास करती है, उनमें संस्कृति होती है। तो हमारी भाषा भी संस्कृत है, हमारी मातृभाषा, देवभाषा, ईश्वर की भाषा, प्रथम भाषा जो अच्छे कार्यों को हमसे कराती है, यज्ञादि उत्तम कर्मों को प्रेरणा देती है ये भाषा, ये शास्त्र हमारे। तो त्रयंबकम कार्य जगत, कारण जगत और हम सब जीवों के स्वामी हे परमेश्वर, आपको हम यजन द्वारा, यज्ञ द्वारा पुकारते हैं, आपकी स्तुति, प्रार्थना, उपासना करते हैं, आपका जप करते हैं, आपको जपते हैं, आपका ध्यान करते हैं। सुगंधिम पुष्टिवर्धनम, बोलिए सुगंधिम पुष्टिवर्धनम। आप इस जगत में सुगंधि और पुष्टि को बढ़ाने वाले हैं, बढ़ा रहे हैं। तो इस जगत में हमें पुष्ट कौन कर रहा है? इस जगत में हमें पुष्टि, हमारे शरीरों की पुष्टि कौन कर रहा है? अन्न, जल, वायु, ऑक्सीजन और सब्जियां, वनस्पतियां, फ्रूट्स, फल। तो इन सब से हमारा शरीर पुष्ट हो रहा है। और ये किसका क्रिएशन है? ये किसकी रचना है? ये जगत परमेश्वर की। हमने तो बनाया नहीं इन चीजों को, ये बीज हमने नहीं बनाए, ये वृक्ष इतने सारे हमने नहीं बनाए, इनके बीज हमने नहीं बनाए। तो इनको उपयोग में हम ले आते हैं, लेकिन इनको उपयोगी बनाने वाला सारे जगत को, सूर्य को हमने नहीं बनाया, पृथ्वी को हमने नहीं बनाया, वायुमंडल को हमने नहीं बनाया, हम केवल इनका उपभोग कर रहे हैं। तो आप सुगंधि और पुष्टि को जगत में बढ़ा रहे हैं। उर्वारुकमिव बंधनात्, उर्वा कहते हैं खरबूजे को, उर्वारुकम जैसे खरबूजा, ककड़ी या पके हुए फल, बंधनात् बंधन से, अपनी लता से, अपने डंठल से पक करके छूट जाते हैं, रसयुक्त हो जाते हैं, वैसे मुझे मृत्योर मुक्षीय, मृत्यु से मुक्षीय छुड़ा दो, मुझे जन्म मरण के बंधनों से, रोगों से, शोक से, अवसाद से, तनाव से, बीमारियों से, दुखों से, मुक्ति से इन्हें मुक्त कर, मुझे छुड़ा दो, मुझे इनसे मुक्त कर दो बंधनों से। माँ अमृतात, माँ माने मत करो बंधन, अमृतात मुझे अमृत से, अपने आनंद स्वरूप से, अपने ज्ञान स्वरूप से मुझे कभी अपने से अलग वियुक्त मत करो। पंडित जी तो थोड़ा हमें ब्रीफ में आगे कर लीजिए, क्योंकि लोगों के घरों में कुंड में अग्नि की प्रॉब्लम आ रही है, इतनी देर सस्टेन नहीं कर पा रहे। तो हाँ जी, हाँ जी। तो इसलिए हम लोग इस मंत्र को बोलते हुए 108 बार आहुतियां करेंगे। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। अब घी सामग्री से आहुतियां देते रहिए और समिधाएं कम हों तो लगाते रहिए अग्निकुंड में। ओम अयंत इत्मात् ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। आप सबके हमारे हवन कुंड छोटे हैं, इसलिए सामग्री बहुत कम मात्रा में प्रयोग कीजिए और समिधाएं भी कम लगाइए। ओम अयंत ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। थोड़ी थोड़ी सामग्री लगाओ। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। वो थोड़ी थोड़ी सामग्री प्रयोग कीजिए, हवन कुंड भर जाएंगे। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। जिन्हें घी सामग्री लेना हो वो वितरण कर लें आपस में और स्थान भी बदल लें। त्र्यंबकम यजामहे, जो कारण कार्य जगत और हम सब जीवों का स्वामी है, हम उसका यजन करते हैं, उसकी आज्ञा का पालन करते हैं यज्ञ करके। सुगंधिम पुष्टिवर्धनम, जो जगत में सुगंधि और हमारी पुष्टि को कर रहा है, बढ़ा रहा है, हमें पुष्ट कर रहा है। उर्वारुकमिव बंधनात्, जैसे खरबूजा आदि फल पकने पर रसयुक्त हो जाता है बंधन से छूट करके, वैसे मृत्यु और मुक्षीय, मुझे मृत्यु आदि दुखों से छुड़ा दो। माँ अमृतात, मुझे स्वयं से दूर, अमृत से दूर मत करो। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात्। स्वाहा। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात्। स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। घर का एक सदस्य जिनके पास घी कम हो गया हो उनको गर्म करके दे दें और सामग्री का वितरण भी कर लें। जिनके पास कम हो सामग्री ले लीजिए। समिधाएं कम हो तो चयन कर लें हवन कुंड में। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। जिन्होंने आहुति नहीं दी है वो 3 मंत्र हैं और इस मंत्र से आहुतियां करेंगे, कर लें। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। अब हम गायत्री मंत्रों से 11 गायत्री मंत्रों से यज्ञ करेंगे, आहुतियां देंगे। जिन परिजनों ने आहुतियां नहीं दी हैं उन्हें भी आप लोग बुला लीजिए। सामग्री घी ले लीजिए, कुछ समिधाएं लगानी हो यज्ञ कुंड में उनका स्थापन कर लीजिए। पहले एक गायत्री मंत्र का पाठ करेंगे, फिर उसका अर्थ जानेंगे, फिर आहुतियां करेंगे। तो सबसे पहले गायत्री मंत्र का एक बार पाठ कीजिए, सभी बोलिए। ओम भूर भुवः स्वः तत् सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम हे सर्वरक्षक परमेश्वर, आप भूस्वरूप हैं, हमें जन्म देने वाले हैं। आप भुवः स्वरूप हैं, सब दुखों से रहित हैं और हमें सब दुखों से छुड़ाने वाले हैं। आप स्व स्वरूप हैं, आनंद स्वरूप हैं और हमें सब सुखों की प्राप्ति कराने वाले हैं। तत् आप सवितुः सृष्टि को उत्पन्न करने वाले हैं, सूर्य आदि प्रकाशकों के प्रकाशक हैं, सविता स्वरूप हैं, वरेण्यम स्वरूप हैं, वरण करने योग्य हैं, भर्गः स्वरूप हैं, सब क्लेशों के नाशक हैं, देव स्वरूप हैं, दाता स्वरूप हैं। धीमहि, हम आपके इन दिव्य गुणों को, इस स्वरूप को धारण करें, इसलिए यह आप न हमारी धियः बुद्धियों को प्रचोदयात यज्ञादि शुभ कर्मों में, परोपकार में प्रेरणा कीजिए। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। स्वाहा के बहुत सारे अर्थ हैं। स्वाहा का अर्थ है सत्य बोलना। जो भी मंत्र में हम ईश्वर के विषय में बोल रहे हैं, ईश्वर के गुणों को कथन कर रहे हैं, वह सत्य ही है। हम सच बोलें, मधुर बोलें, सार्थक बोलें, हितकारी बोलें, मधुर बोलें, ये सब सत्य के अर्थ हैं, स्वाहा के अर्थ हैं। ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च स्वाहा। ओम स्तुता मया वरदा वेदमाता प्रचोदयन्तां पावमानी द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकम् स्वाहा। ॐ आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामाराष्ट्रे राजन्यः शूरैषव्योतिव्याधि महारथो जायताम्। दोग्ध्रीधेनुर्वोढा नटवानाशुः सप्तिः पुरन्ध्र्योषाः जिष्णुरथेष्ठाः सभेयो युवास्य यजमानस्य वीरो जायताम्। निकामे निकामे नः पर्जन्यो वर्षतु फलवत्यो न ओषधयः पच्यन्ताम्। योगक्षेमो नः कल्पताम्। स्वाहा। ॐ द्यहु शान्तिरन्तरिक्षं शान्तिपृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। स्वाहा। ॐ सर्वं वै पूर्णं। स्वाहा। ॐ सर्वं वै पूर्णं। स्वाहा। ॐ सर्वं वै पूर्णं। स्वाहा। अब बचा हुआ घी सभी अग्नि में छोड़ देंगे। ॐ वसुः पवित्रमसि शतधारं वसुः पवित्रमसि सहस्रधारं देवस्त्वा सविता पुनातु वसुः पवित्रेण शतधारेण सुप्त्वा कामधुक्षः। प्रार्थना। हे सर्वाधार सर्वांतर्यामीन परमेश्वर, तुम अनंत काल से अपने उपकारों की वर्षा किए जाते हो। प्राणी मात्र की संपूर्ण शुभकामनाओं को आप ही प्रतिक्षण पूर्ण करते हो। हमारे लिए जो कुछ शुभ है तथा हितकर है उसे तुम बिना मांगे स्वयं हमारी झोली में डालते जाते हो। तुम्हारे आंचल में अविचल शांति तथा आनंद का वास है। तुम्हारी चरण शरण की शीतल छाया में परम तृप्ति है, शाश्वत सुख की उपलब्धि है तथा सब अभिलषित पदार्थों की प्राप्ति है। हे जगत पिता परमेश्वर, हम में सच्ची श्रद्धा तथा विश्वास हो, हम तुम्हारी अमृतमयी गोद में बैठने के अधिकारी बने, पात्र बने। अंतःकरण तथा संकीर्णता की सब क्षुद्र भावनाओं से हम ऊंचे उठें। काम, क्रोध, लोभ, मोह, ईर्ष्या, द्वेष इत्यादि कुटिल भावनाओं तथा इन सब मलिन वासनाओं को हम दूर करें। अपने हृदय की नासुरी प्रवृत्तियों के साथ युद्ध में विजय पाने के लिए हे प्रभु, हम तुम्हें पुकारते हैं और तुम्हारा आंचल पकड़ते हैं। हे परम पावन प्रभु, हम में सात्विक वृत्तियां जागृत हों। क्षमा, सरलता, स्थिरता, निर्भयता, अहंकार शून्यता इत्यादि शुभ भावनाएं हमारी संपत्ति हों। हमारा शरीर स्वस्थ तथा परिपुष्ट हो, मन सूक्ष्म तथा उन्नत हो, आत्मा पवित्र तथा सुंदर हो। तुम्हारे संस्पर्श से, भक्ति से, आज्ञा पालन से, यज्ञों से हमारी सारी शक्तियां विकसित हों। हृदय दया तथा सहानुभूति से भरा हो, हमारी वाणी में मिठास हो तथा दृष्टि में प्यार हो। विद्या और ज्ञान से हम परिपूर्ण हो, हमारा व्यक्तित्व महान तथा विशाल हो। हे प्रभु, अपने आशीर्वादों की वर्षा करो। दीनाति दीनों के मध्य में विचरने वाले तुम्हारे चरणारविंदों में हमारा जीवन अर्पित हो। इसे अपनी सेवा में लेकर हमें कृतार्थ करें। ओम शांति शांति शांति। यज्ञ प्रभु हमारे भाव उज्ज्वल कीजिए, छोड़ देवे छल कपट को, मानसिक बल दीजिए। वेद की बोले ऋचाएं सत्य को धारण करे, हर्ष में हो मग्न सारे, शोक सागर से तरे। अश्वमेधादिक रचाएं यज्ञ पर उपकार को, धर्म मर्यादा चला कर लाभ दे संसार को। नित्य श्रद्धा भक्ति से यज्ञादि हम करते रहे, रोग पीड़ित विश्व के संताप सब हरते रहे। भावना मिट जाए मन से, पाप अत्याचार की कामनाएं पूर्ण होवे, यज्ञ से नर नारी की। लाभकारी को अवन हर प्राणधारी के लिए, वायु जल सर्वत्र हो शुभ गंध को धारण किए। स्वार्थ भाव मिटे हमारा, प्रेम पथ विस्तार हो, इदनमम का सार्थक प्रत्येक में व्यवहार हो। हाथ जोड़ झुकाए मस्तक, वंदना हम कर रहे, नाथ करुणा रूप करुणा आपकी सब पर रहे। पूजनीय प्रभो हमारे, भाव उज्ज्वल कीजिए, छोड़ देवे छल कपट को, मानसिक बल दीजिए प्रभु, आत्मिक बल दीजिए। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःख भाग् भवेत्। सुखी बसे संसार सब, दुखिया रहे न को, ये अभिलाषा हम सब की, मेरे भगवन पूरन हो। विद्या बुद्धि तेज बल सबके भीतर हो, दुग्ध पुत्र धन धान्य से वंचित रहे न को। आपकी भक्ति प्रेम से मन होवे भरपूर, राग द्वेष से चित्त मेरा कोसों भागे दूर। मिले भरोसा आपका हमें सदा जगदीश, आशा तेरे धाम की बनी रहे ममई। पाप से हमें बचाइए करके दया दयाल, अपना भक्त बनाए कर सबको करो निहाल। दिल में दया उदारता, मन में प्रेम अपार, धैर्य हृदय में वीरता, सबको दो करता। हाथ जोड़ विनती करूं, सुनिए कृपा निधान। साधु संगत सुख दीजिए, दया नम्रता दान। साधु संगत सुख दीजिए, दया नम्रता दान। अब रंजना जी अपना भजन प्रस्तुत करेंगी। करना पड़ेगा। नमस्ते जी, आवाज आ रही है जी मेरी? जी आ रही है, जी आ रही है। बहुत सुंदर भजन है। हमें कैसी भी समस्या हो, कैसी भी तकलीफ का समय हो, ईश्वर की शरण में रहना चाहिए। वही सारी समस्याओं से हमें पार लगाएगा। शरण में आए हैं हम तुम्हारी, शरण में आए है हम तुम्हारी, दया करो हे कृपालु भगवन, दया करो हे कृपालु भगवन, शरण में आए है हम तुम्हारी, संभालो बिगड़ी दशा हमारी, संभालो बिगड़ी दशा हमारी, दया करो हे दयालु भगवन, शरण में आए है हम तुम्हारी।